श्री भाष्यकार अवयव विशेष श्लोकम मस्तकः श्रीशठारातिः नाथार्यो मुखमण्डलम् नेत्रयुग्मं सरोजाक्षः कपोलौ राघवस्तथा मस्तकः श्रीशठारातिः नाथार्यो मुखमण्डलम् नेत्रयुग्मं सरोजाक्षः कपोलौ राघवस्तथा वक्षस्थलं यामुनार्यः कंठः पूर्णो महांस्तथा गोष्ठीपूर्णो बाहुयुग्मं शैलपूर्णः स्तनद्वयं कुक्षिस्तु वररंगार्यः पृष्ठं मालाधरस्तथा कटिः काञ्ची मुनेर्ज्ञेयः गोविन्दार्यो नितम्बकः भट्टवेदान्तिनौ जङ्घे ऊरुयुग्मं जगद्गुरुः जानुयुग्मं कृष्णपादो लोकार्यः पादपंकजे श्रीशैलनाथस्तद्रेका पादुके वरयोगिराट् पुण्ड्रः सेनापतिः प्रोक्तः सूत्रं पूरपतिस्तथा भागिनेयस्त्रिदण्डश्च काषायश्चान्द्रपूर्णकः मालाश्च कुरुकेशार्यः छाया श्रीचापकिङ्करः एवं रामानुजार्यस्य अवयवान् अखिलान् गुरून् महांतं चावयविनं रामानुजमुनिं भजे गुरुमूर्त्यात्मयोगीन्द्रं योध्यायेत् प्रत्यहं नरः सर्वान् कामान् अवाप्नोति लभे चान्ते परं पदं गुरुमूर्त्यात्मयोगीन्द्रं योध्यायेत् प्रत्यहं नरः सर्वान् कामान् अवाप्नोति लभे चान्ते परं पदम् इति श्री भाष्यकार अवयव विशेष श्लोकम समाप्तम्।